स्वामी अखंडानंद सरस्वती विरचितम श्रीमद् हनुमत स्तोत्रम श्री हरि। सिंदूरांगम दरोद्यन मदनयन युगम मूर्त दिव्यानुरागम काश्मीरालिप्त भालम ललित तुलसिका मालमुत्तान बालम हर्षोन्मत्तम हरीन्द्रम रघुकुल तिलक ध्यान सत्तम स्मितांचद वक्त्रम रोमांच चंचत तनुमरुणपटम मारुतिं चिंतयेहम। दिव्यकल्पद्रुमाधो मनुरचितमः योगपीठे स्फुरन्तम् धीरोदात्तम् महान्तम् स्थिरनयनयुगोल्लासिशान्तिम् किरन्तम् ब्रह्मैक्यम् चिन्तयन्तम् भ्रमभवमखिलम् भेदमुन्मूल्यसन्तम् स्वान्तश्चित्ते वसन्तम् गुरुपरम् गुरुम् मारुतिं चिन्तयामि। पित्ताधिक्योत्थतापोन्मथिततनुमिमम् शैशवे मूर्छितं च मृत्योर्मूर्त्याभिपन्नम् कृतकटुरवया शूलकुन्तादिमत्या धावन्यो मामरक्षत् करकलितगदो द्रावयंस्तां धृताद्रिः हार्दाकाशे स नित्यं स्फुरतु मनः प्राणसर्वस्वभूतः शान्तो दान्तो मुमुक्षुर्विरतविषयधीर्विश्वमन्तर्विविच्य श्रद्धावित्तोऽनुगच्छेत् गुरुवरचरणम् कोनु लोकेऽल्पसारः सर्वेषाम् साधनानाम् अतिविरहमिह लोच्य चित्ते विषण्णः सम्प्राप्तस्त्वाम् हनुमन्नुपसृत जनता वत्सलाङ्गीकृतोऽहम्। अनिर्वाच्यं किञ्चिन्ननु निगमयन्तु श्रुतिगिरः अवगाहन्तां गाढं मधुररससिन्धुं प्रणयिनः वयं त्वन्यान्धन्यान्ननवकलयन्तस्वहृदये कपीन्द्रं ध्यायेम ज्वलदनलसङ्काशममलम्। यदुत्सङ्गेरङ्गे नवनवतरङ्गाननुभवन् अनङ्गादीन् साङ्गान् जयमजितसङ्गजनितान् अनायासमृङ्गन् शिशुरिवसवात्सल्यजलधी दयोत्तुङ्गापाङ्गच्छविरवतु मां वायुतनयः। मोक्षं धर्मार्थकामान् निरतिशयसुखं चैहि कामुष्मिकार्थान् देवास्त्वत्पादसेवा अपि सरसहृदः प्रायशः प्रार्थयन्ते। मोक्षस्त्वात्मा परोक्षः सहजनिजतनुर्दातृदेयादिदूरः संन्यस्तास्ते त्रयोथाप्यहः मम मनो मारुतेऽन्वेषते त्वाम्। दक्षे विद्यां गदाख्यामितरकरतले जाड्यशैलं विशालं बिभ्रद्रागं समाङ्गे नयनयुगतटे द्वेषवैकट्यमिष्टम्। स्कन्धे त्रैगुण्यसूत्रम् हृदि निहितहरिर्वस्त्रयुग्मावृतोऽसौ
विश्वादिष्ठान भूतान तनुमवगमयन् मारुतिर्ब्रह्म सत्यम् प्राणसंगत्यमत्या गतिरतिरहितो स्पन्दतां संप्रयाति वायुं चाश्लिष्य गाढं परिहृत विषया नाज्यते साञ्जनापि इत्थं संयोगयोगे परशिव कृपया शुद्धबोधो हनुमान् आविर्भूतोऽग्निवर्णो विषय विषयिता भ्रान्तिभूतं हिनस्ति प्राचीं चुम्बन्तमारात् फलमिव मधुरं सूर्यबिम्बं ग्रहीतुं बाल्यादुड्डीय गन्तुं गगनमतिजवादञ्जनोत्सङ्गलोलः मामामेत्यालपन्त्या रुतिमनवदघदृश्यमाणापि पुच्छे पायादस्मान् पायादभिहिति सुभगो मारुतिः सम्प्रहृष्यन् भूयो भूयः प्रमाया रुतिरपि सततम् मारुतिं ब्रह्म वक्ति किं वा मौनोपदेशादवशनवचनं मारुतिः शास्ति शिष्यान् मामामेत्यारुवन्वा जगदखिलमिदं संन्यषेद्दीक्षनेति मास्मिन् शब्दप्रवृत्तिरुतिरिति कलये मारुतिं स्वात्मरूपम् भोजं भोजं च केशैपहृतनवनीतादिकं कामधेनोः कण्ठे कृत्वा च चिन्तामणिमतिसुभगं शम्भुना दत्तमीशत् बाल्यादादाय कल्पद्रुममधुरफलं वायुना नीतमुद्यन् क्षिप्त्वा भित्त्वा च हित्वा चणकमवनिगम् वामरोष्णं पुनातु तिलकललितभालं सङ्कुचकेशजालं स्मितलवलसिताभ्यां लोचनाभ्यां रसालम् कृतकलमलमञ्चन्मालमालं व्यतालम् कलय कलय लौल्यादञ्जनोत्सङ्गलालम् मधुरमधुरं चञ्चद्रागां सुधामिव सन्दधत् हसितलसितं माद्यन्माद्यत् विकासदृगञ्चलम् मृदु मृदु मृदा शान्तं कान्तं मधुदितमञ्चितं मदयति मनोहारं हारं समं ममारुतेः प्रज्ञा प्राणावुपाधि प्रणिहितमतयो भावयन्तीश्वरस्य तावेतौ भाव्यमानो हनुमतिविषये नन्यनिष्ठौ विभातः तस्मादस्येश्वरत्वं श्रुतिशतविहितं ब्रह्मता चार्थसिद्धा स्वात्मा ब्रह्मेति वाक्यादनुभवतु भवान् स्वं हनुमन्तमन्तः बाल्यं निर्विद्यमौनं श्रुतिर्यमपरा बोधशक्त्युत्थभावात् सिद्धं विश्वप्रपञ्चोपशमवचनं मारुतिं स्तौति नूनम् बाल्याद्ब्रह्मात्मसिन्धौ विशेषपृथं नाममूर्तिर्निरस्यन् आसीद्यस्मान्महात्मा गुरुजनवचनात् विस्मृतात् स प्रपञ्चः प्राणो ब्रह्मेति वाक्यं स्फुटयति नितरां मारुतेर्ब्रह्मभावम् वायो त्वं ब्रह्म साक्षादिति च सुखगता
भेदमेव प्रशास्ति ब्रह्मांडानां सहस्रं विघटयितुमलं कालकालाग्निरुद्रं भद्रं वीरं महांतं निजहृदिकलये तद्धनुमन्तमाद्यम् कामोग्रे वर्तते ते श्रुतिरपि जगतां मूलमाख्याति कामम् विश्वस्मिन् सोऽपि सिद्धः पवनतनयजो बद्ध एव स्वपित्रा यो नित्यब्रह्मचारी स किमिह सुतवान् माययेत्युक्तयुक्त्या माया सृष्ट्यादिहेतुस्फुरतुर्दि सदा मारुतिस्वात्मरूपः सामञ्जस्यं न किञ्चित् समरसचरिते निर्विकारे कुमारे ब्रह्माचारे स्थितीनां मतिकृतिततिभिः कल्पितानां गतीनां माया छाया व्यतीते न भवति सुतरां सुप्तिरुक्तिश्च यस्मात् तस्माच्छास्त्रप्रसिद्धं परममृतमजं ब्रह्म यत्तद्धनुमान् पृथ्वीदेहोऽन्यरूपो जलमुरुधिरवत् वह्निरौष्ण्यादिरूपः वायुः प्राणावकाशो गगनमपि महान् बुद्धिरूपेण दृष्टः ईशो जीवः सुषुप्तं प्रकृतिरपि परिणामवन्तश्च सर्वे व्यष्टित्वं संभजन्ते विकृतिविरहितश्चिद्वपुश्रीहनुमान् यत्सच्चिद्ब्रह्म माया शबलितमभवत् कारणं सर्वशक्ति सर्वेशः सर्वजीवः प्रकृतिरपि गुणा बुद्धिराद्यं च कार्यम् ब्रह्मा विष्णुश्च रुद्रः कृतिमतिविलसत् भेदवाक्चापि सर्वं निर्मायं तद्विशुद्धं कपिवरवपुषानन्दरूपं च कास्ति ध्यायं ध्यायं हृदब्जे नवरसललितं जानकी प्राणनाथं गायं गायं मुखाब्जे मृदु मृदु मधुरं सामवद्रामनाम पायं पायं च लीलामृतमकुलसुखं सम्मुखं यः सखीना स्मायं स्मायं हनुमान् वितरतु सततं प्रेमसम्पन्मधूनि क्षमा क्षमस्नेहरसोऽग्निवर्णः बलानिलो व्योमविशालवक्षाः मनोमयोर्केन्द्रसमानदृष्टिः स्फुटाष्टमूर्तिर्ध्रुवमाञ्जनेयः सुग्रीवशुद्धसख्या चरितमभिलषन् रामभद्रेण सार्धम् सङ्कोचाद्गौरवोत्थाद् रघुपतिहृदयं नास्पृशद्भक्तिनम्रः हस्ताभ्यान्तौ गृहीत्वा स्मितललितमुखो गाढमालिङ्गयन्द्वा आश्लिष्यन्नाञ्जनेयो जयति यतिपतिर्गोचरो नस्त्रिमूर्तिः श्रुत्वा शोकवनीगतामवनिजाम् आदाय गुर्वीं गदां हेमाभं महसोज्ज्वलं ज्वलितधृग् देहं महत्त्वं नयन् हुं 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 कृतिझङ्कृतोतिरभसात् पद्भ्यां महीं कम्पयन् क्षुभ्यन् प्राण इवाखिलश्च जगतो व्याप्राणजन्म हरिः उद्यत्कल्लोललोलं त्रिगुणमयमहावातसम्पातघातैः मोहग्राहं स्वरूपानधिगमसलिलं दृश्यमानार्थसिन्धुम्
सन्ति यस्पर्शशून्यो धविमति महतीं कर्मदेहाखिलङ्कां धुन्वन्वैराग्यबोधो परमपरतनुर्मारुतिस्सन्निधत्तां आत्मानं ब्रह्मबुद्ध्वा नियतमति यत् वृक्षमूलं श्रयेत यस्मादादेहदुर्गं निवसति नितरां शान्तिरत्रेति विद्वान् नूनं श्रुत्यैव सीतां दशमुखनगरे शिंशपामूलसंस्थां निश्चिन्वन् मारुतिस्तामलभत विपिने रामतत्त्वात्मदर्शी पुच्छं ब्रह्म प्रतिष्ठेत्यनुवचनपरा शाश्वतिस्तैत्तिरीया किं स्वित् कश्चित् विपश्चित् कलयति नितरां ब्रह्मपुच्छं कुतश्चित् दृष्टं दृष्टं हनूमाननुभवति बृहत् पुच्छसंस्थेन तेन बोधाख्येनाग्निना यद्दशमुखवसतिं हे ममायां ददाह प्राणेशो राघवो मां स्मरति मम कथां वापिहं हो हनुमन् सीता पृष्टस्य ऊचे रघुपतिर्निशं त्वन्मयस्त्वामुपास्ते बाह्यान्तर्भावशून्यश्चिदमृतकरुणा सागरो नागरोऽपि पश्यन्नाराल्लतादौ निगमयति मुहुर्जागरे श्लिष्यति त्वाम् लङ्कायां किं कलङ्का नपकृतवपुषा जानकी जीवतीति पृष्टो रामेण वक्तुं प्रणयविनयवान् माधुरीं तामनीशः सिद्ध्यन् मुह्यन् प्रमाद्यन् मुखमवनमयन् रुद्धकण्ठो हनुमान् लोलल्लाङ्गूललोमामतिलवरहितः केवलं रोदिति स्म सर्वेषामिन्द्रियाणां श्रुतिमुपसरता मार्ग एवावरुद्धः प्राणानाश्लिष्यतान्तर्धृतरनिगडे स्पन्दितास्ते विनूनम् आत्मान्विष्टोऽपि देहे न मिलति निपुणं राघवेणैक्यमाप्तः भूयो मृत्युर्निराशः सुखयितुमभवन् मारुते मामभीष्टः श्रीसीतारामचन्द्रोदितमधुररसोद्गारिपीयूषसार सन्देशादानदानप्रभृतिकृतिकृति निर्जनारण्यवृत्तिः स्मारं स्मारं तदन्तस्थितपरमरसाद्वैतसंश्लेषभावम् स्वात्मोऽसङ्गस्थदिव्यद्युगमिलनसुखं मारुतिः संयतानि लङ्केशं भ्रातरं यच्छरणमुपगतं शङ्कमानोऽव्यमृक्षत सुग्रीवस्तद्धनुमान्मतिगतिविकलो वामुखः पर्यतप्यत रामादेशं निशम्यो छलदमलमना वक्षसाश्लिष्य गाढम् तत्पादाब्जं प्रणेष्यन् प्रणयपुलकितः साश्रुमाद्यन् नृत्यत शेषोत्थानासमर्थं करतलकलया रावणं मूर्छयित्वा कृत्वाङ्के तस्य शक्त्या विहतफणिपतिं शेषणेदान् महात्मा रामो जीवेत्यपश्यत् करुणकरुणया जीवयत्स्वं च तं च तत्स्वाधीनां हनुमान्
विशदयति न किं शेषशेषव्यवस्था। नन्दिग्रामोपकण्ठे प्रियतमविरहात् छिद्यमानान्तरङ्गम् सौभाग्यं भक्तिभाजां भरतमुपगतः प्राञ्जलिः प्राह प्रह्वम् श्रीरामेत्याञ्जनेयस्तदवकलनजा नन्दमग्नेन तेन तद्वक्षस्थेन माल्यै कृतनिजवपुषा श्रद्धरोऽस्मान् विभर्तु। हारं भिन्दन् सभायां जनकतनुजयो पाहृतं श्रीहनुमान् क्षिप्तो लोकैरवोचन् निजपरमधनं राघवोऽन्विष्यतेऽस्मिन् किं रामस्तेऽन्तरङ्गे निवसति न हि किं वक्ष उत्पाट्य सद्यः बाह्येऽन्यत्पद्मरागोऽत्यभिहृदयमधानीलपुष्पोत्थशोभा। पृथिव्यासौरभ्यं सलिलरसमादाय मधुरम् सुसौन्दर्यं वन्नेरनिलकलितस्पर्शसुभगम् इदन्ता नैवेद्यं नभसि विहितं हृत्प्रणीतम् हनूमानात्मस्थो नवनवरसोष्णातु सुचिरम्। विष्णुशेषाङ्कशायी यदुकुलतिलकश्चापि शेषानुयायी तस्मादर्वात् प्रसिद्धौ प्रकृतिपरतमा ब्रह्मतां किं लभेताम्। शेषो रामानुयायी रघुकुलतिलकोत्सङ्गशायी च तस्य ब्रह्मत्वं संयतानि दितिरसहसितान् मारुतिर्मामगादी। विद्या विद्या असङ्ख्या नवरसरसिताः कानकृष्णस्य कान्ताः लक्ष्मीं नीलाम्भुवं च त्रिगुणरसमयीः सेवते शेषशायी। सीतां विद्यामनन्यामुदवहदमलां राघवेन्द्रोऽप्यनन्यः स्त्रीमायास्पर्शशून्यो मम मनसि सदा मारुतिर्ब्रह्मभाति। देहपात्रं जीवनं स्नेहधारा वर्तिः प्राणा ज्योतिरात्मैष जीवः वाचोध्वानं चापलं नृत्यमित्थं स्वारार्तिक्यं मारुतेश्चिन्तयेऽहम्। विस्फुर्जद्ब्रह्मचर्य स्फुरदलघुबलो लक्ष्मणोल्लागहेतुः गन्धोन्मादौषधस्या हरणदूषणया कालनेमिं निहत्य सङ्ग्रामे पुष्कराख्यं निधनमुपगतं मारुतश्रीहनुमान् मृत्योराच्छिद्यलोके कृतनिजमरणो मुक्ततां सत्स्फुटार्थान्। अन्योन्यं प्रीतिमन्तौ स्मितललितमिलल्लोचनाभ्यां पुरस्ता पश्यन्तौ संसदन्तर्निहृतमतिरसात् बिम्बितां स्वामभिख्यान्। सीतारामौ हनुमान् मधुररसकृति चामरं चालयन्तौ दर्शं दर्शं प्रमोदात् पुलकचितवपुर्वर्षति स्माश्रुधारा। व्यक्तिस्थूलाथ सूक्ष्मा दृशिविषयतया प्राकृति प्राकृती वापि अन्तर्यामिण्यनन्ते तरतमतरला शिष्यतामेव धत्ते। अश्रान्तं पारतन्त्र्यन्ननुवहति ततो दृष्टदृश्यो हनुमान्
बुद्धस्या बुद्धतत्त्वस्य चितनुसमता मोहितुं दासमूर्तिः। देहाहंकार सारं भ्रमकृतमखिलं वेदमुद्भेतुमाराध। आत्मा दृश्य प्रपंचादितरेति मतिं शास्ति सर्वात्मदर्शी। अद्वैताखंडबोधं जगदजरमजं पूर्णमानंदसांद्रं मन्ये विद्वान् हनुमान् प्रकटपशुवपुर्ब्रह्मतामाह तस्य। अस्वातंत्र्यं तु दुःखं स्ववशमिह सुखं प्राह कश्चिन्मनीषी। आस्तां देहात्मनां तन्निजपरमनसां बन्धनोन्मूलनाय। बुद्धानामित्थमिष्टं न भवति परतः कोशवद्देहभाजां। मन्ये तज्ञो हनुमान् परवशवक्षा तत्त्वमेतज्जगाद। देहस्यापारतन्त्र्यं कथमनुमनुतां क्षेमुषीमान् विरक्तः। अन्नाम्भोवन्निवायु प्रभृतिपरवशस्याचितोऽन्योन्मुखस्य। आहारेहापिपासा व्यसनशतजरा मृत्युरोगार्दितस्य। ब्रह्मज्ञश्रीहनुमच्चरमनुसरन् नष्टमोहो मनस्वी। यस्यान्तर्देशलेशे विहरति भगवान् सीतया रामभद्रः। सर्वज्ञः सर्वशास्ता समुदयगतो मायया कारणात्मा। सर्वाधिष्ठानभूतं चिदमृतममितं कारणातीतमन्तः। बाह्यान्तः पूर्वपश्चाद्रहितमहमहं भावये मारुतिं तम्। यत्किञ्चिन्नामरूपात्मकमिदमखिलं भासते वस्तु दृश्यं तन्नानादेशकालाशितमपि च तयोर्भेदकं सिद्धिमूलम्। अन्योन्यापाश्रयत्वान्न भवति सुतरां तत्रैवास्तवार्था। तन्मूलं तत्प्रकाशस्तदुदयविलयस्तत्स्वरूपो हनुमान्। स्थूलं हित्वा पदार्थं गणकगणपतिः दिग्विभागोपपत्यै। नेशस्तस्मान्निरंशाद्दिगितिमतिमतान् इच्छताप्यभ्युपेयम्। एकस्यां वा समस्यां दिशि जन लभते दृश्यभावस्वभूमिं। तस्मादिक्षब्दलक्ष्यं बृहदिति भणितं ब्रह्ममूर्तं हनुमान्। योऽयं कालः प्रसिद्धः किं निरवयवस्तद्विरोधोत्थवेत्थम्। सम्यग्मीमांस्यमानो व्यवसितमतिभिर्नेतिकाञ्चिद्विभक्तिम्। कल्पान्तोऽसौ कलाद्यः परिणतिकलनाकल्पितो भाति सांशः। तत्कार्येक्षाक्षणार्थक्षयविति तवपुर्मारुतिश्चाकसीति। निर्मर्यादो महान् सन्ननुरपि च भवन् किन्नु कश्चित् पदार्थः। प्रेक्षावद्भिः प्रयत्नान्नयन पथिकतां नीयते न्याययुक्त्या। तन्मध्ये भासमानं भवमखिलमिमं भ्रान्तिभूतं विभाव्य। भावे भावे विभातं भयरहितपदं भावये वायुसूनुम्। यावन्तो रूपभेदास्फुरणपथगताः
रेखयो लिख्यमाना सा बिंदुत्थाथ बिंदुः परिणतिवशतः स्पन्दते संख्यरूपैः दृग्दृश्यत्वादिदूरे किमिति परिणतिः कल्पितोपासनार्थेति अध्यारोपापवादावधि निरवधिकम् हम हनुमन्तमीरे वाक्यादर्थ प्रसिद्ध पद समुदयतो वाक्यजातं पदानि वर्णैस्ते च स्वरेभ्यः स्वरवितरहो नादजन्यास चैतः आघातोपाधिभिन्नो कचटतपयशात् प्राप्य नाना विवर्ता दत्ते ध्यारोपितार्थो ननु निखिल जगन् नाम मूर्तिर्हनुमान् योऽन्तस्थो वागुपाधिः परिणमति मुहुर्नामरूपेण सोऽयम् नेत्रश्रोत्रादिसङ्गो वहति विषयतां हस्तसङ्गात्क्रियात्वम् मायाभिर्ज्योतिषां यद्यो विषयपदगतश्चाश्रयत्वं प्रयातः तद्रूपश्चापि सत्यः समविषमतया भासते सौ हनुमान् वर्गोऽसाविन्द्रियाणामनुभवति सदा स्वं सजातीयमर्थम् वैजात्यं गृह्यमाणम् निपुणतरदृशा वीक्षते नात्र किञ्चिद् यद्यत्पश्याम्यहं तच्चिदिति मम चितो दर्शनाच्चित्तशून्यात् तच्चिच्चेत्यादिभेदो जितसहजतनुर्वायुसूनुः समात्मा कः सन्धिर्द्रष्टुदृश्यो भयपदविदितस्यार्थभेदस्य कर्ता दृश्यञ्चेद्भेद्यरूपं यदि च तदितरो द्रष्टुदास्यानुभूते तत्त्वस्याज्ञानमेतान् रचयति विविधान् द्रष्टुदृश्यादिभेदान् ज्ञानादुत्सारितस्मिन्ननुभवकपिराट् राजते द्वैतरूपः सिन्धुर्वास्यान्नभो वा नयनविषयतां प्राप्य भातोऽन्यथैव नीलत्वं गृह्यमाणं ग्रहणपथगता योग्यतां संजनक्ति वृत्त्या सन्दृश्यमानोऽन्यथयति सहजं यत्स्वरूपं हनुमान् तत्सिद्धोऽनन्ततत्त्वाग्रहणसहकृतः कृत्रिमोऽयं प्रपञ्चः कार्यत्वे निश्चिते किं प्रतिफलति जगत् कारणं वस्तु किञ्चित् अज्ञात्वा कारणं वा जगति न च बुधः कार्यतां निश्चिनोति अन्योन्याधीनबोधा तदुभयरचना वास्तवी कल्पनोत्था तत्कल्पानल्पतल्पश्चिदमृतरससन् मात्रमूर्तिर्हनुमान् सद्वा सत्कारणं स्यात् तदुभयमिलितं तद्व्यतीतं वस्तु वन्ध्यापुत्रायितं तज्जनितमिति विदः कार्यतां प्रत्यषेधन् भूतं वा भूतमाहो नहि भवति जगत् तत्त्वतो मायया वा तज्जातिस्पर्शशून्यो गतिविगतिमत् जालकालो हनुमान् कस्माज्जाताथ कस्मिन् श्रुतिरुपरमते केन को वेति वेत्ति कालारम्भान्तदम्भं मतिविषयतया किं प्रमाता निमीते
तत्सृष्ट्युत्पादनाशार्थकमलधृतकथा जालमाराद्विसृज्य दृङ्मात्रं स्वं प्रपञ्चाकृतिमवकलये मारुतिं निर्विशेषम् आधेयोऽयं प्रपञ्चो ह्यवयवसहितः स्वस्य सिद्ध्यै निरंशाम् सिद्धां स्वाधारसत्तां निगमयति ततश्चारितार्थ्यं समेति तस्यामस्यामलेशश्चितिसमयदिशा वस्तुजातस्य कश्चित् आनन्त्यादंशवंशाश्रितमतिगतिकस्याञ्जनेयाख्य मूर्त्या का यः किं कर्म जन्मा ननु तनुजनितं कर्म वा नो भयं तत् पौर्वापर्यापसिद्धेर्युगपदिति तदा हेतुकार्यत्वहानिः साधुत्वे स्वीकृते सा जनितजनकता रूपिता ज्ञानमूला पारम्पर्यं च तद्वत् तदुभयविदुरो मारुतिः सिद्ध आत्मा शान्तो ब्रह्मात्मकत्वाद् रघुपतिपदयोर्दास्यवान् भक्तसख्यः शृङ्गारी युग्मरागारुणविमलवपुर्वत्सलो निर्गलीतम् भावानां सामरस्यात्तनुमनुभवतां संज्ञया पञ्चवक्त्रः मध्ये चित्तं स नित्यं मधुमुदितैवोच्छृङ्खलं खेलतान्नः रघुपतिसेवाः सकला भरतादिविराहुताः प्रेक्ष्य जृम्भां प्रतीक्षमाणश्छोटयितुं वानरो जीयात् आनेतुं पानीयं सीतार्थं राघवं च वीजयितुं वर्धितबाहुर्युगपत् प्रसादयं स्तौ हरिर्जयति धृतसिन्दूरो गच्छेदन्तः पुरमिति निशम्य रामवचः सिन्दूराक्तशरीरो गन्तुं कृतदीः कपि स्फुरतु दृप्यन्तं विष्णुवाहं लघुकरतलो वेगतश्चापि धुन्वन् रुन्धन्तश्चक्रपिण्डं मुखसुखविवरे न्यस्य कृष्णाख्य रामम् रज्जन् दृष्ट्वा च सत्यां जनकतनुजनुस्थानसंस्थां हनुमान् केत्या पृच्छन् सहास्यन् हरिमवकलयन् सस्मितोऽस्मान् धिनोतु महीयन्तां ब्रह्मण्यवहितधियस्वे महिम्नि प्रमोदन्तां पुण्यैर्विहितमतयो नन्दनवने वयं शून्यारण्ये कटुविरटिते मर्कटभटैः अटन्तोटन्तस्तं विकटहनुमन्तं चिनुमहे समागत्य विद्या परोपाहितं साप्यनुभं परं तत्त्वमाविष्करोतु वयं वायुजायाममायाममायं हनुमज्जनीमञ्जनामञ्जयामः स्मारं स्मारं रघुपतिपदं सम्पदं भक्तिभाजाः हारं हारं हृदयममदं सज्जनानां स्मितेन कारं कारं तरुणकरुणां संविधातुं शरण्यः धारं भारं मृदुमृदुपदं मारुतिर्मां प्रयाति सिन्दूराद्रिनिभेन दिव्यवपुषा नृत्यन्तमत्यद्भुतम्
गायन्तं करतालताललितं रामेति रोमाञ्चितम् प्रेमार्द्रेण हृदाश्रयेषु विततीर्वर्षन्तमञ्जत्स्मितम् स्वानन्दोन्मदलोचनं धृतुलसद् रक्ताम्बरं मारुतिम् नौमि श्रीहनुमन्तमन्तरनुरागं व्यञ्जयन्तं ध्रुवम् सिन्दूरारुणविग्रहं सर्दयाह्लादस्मिताञ्चन्मुखम् अर्धोन्मीलितलोचनं रघुपतिं ध्यायन्तमानन्दितम् वीणोद्यत्स्वरमूर्च्छिताखिल जगत् चित्तं स्वचित्ते स्थितम् कामार्थावर्तयन्तां विषयपरवशाः लौकिकोत्थानमानाः वाञ्छन्तोऽन्तर्व्यवस्थां वर्णपरसुखां धर्ममाराधयन्तु आकाङ्क्षन्तश्च मोक्षं श्रुतिमतिमहितं ब्रह्मभावं विदन्तु हित्वा तन्नैरपेक्षान्निखिलमिह वयं वायुसूनुं भजामः यथा धातुराश्लिष्यते प्रत्ययेन ततः सत्पदं तं तमर्थं व्यनक्ति तथा चाञ्जना प्राणमालिङ्ग्यसूते सुतं बोधमाञ्जीत्स तत्त्वं पराख्यम् विधेसङ्गतो भावनायं प्रसूते सुतं कर्मसंज्ञं स देहं बिभर्तु वयं त्वञ्जना वायुसंयोगसिद्धम् जगत्प्राणदं प्राणमूलं प्रपन्नाः सौन्दर्योद्यत्सुधाब्धिं मधुररसविधिं लास्यसङ्गीतसिद्धम् शुद्धं बुद्धं हरीन्द्रं मदनपरवशा वानरी काचिदैच्छत् सुग्रीवाग्रेशमाया मनशन परमा केशतः सन्निगृह्य कर्षन् कर्षन्नभस्थः प्रकटकटकटो हासयद्वानरेन्द्रान् इति श्रीमद्भनुमत्स्तोत्रं सम्पूर्णम्।